श्रीमद्भागवते अष्टमस्कन्धे अथ द्वाविंशोऽध्यायः श्रीशुक उवाच एवं विप्रकृतो राजन् बलिर्भगवता सुरः विद्यमानोऽप्यभिन्नात्मा प्रत्याहा विक्लवं वचः बलिरुवाच यद्युत्तमश्लोक भवान् ममेरितम् वचो व्यलीकं सुरवर्यमन्यते करोमृतं तन्न भवेत् प्रलम्भनं पदं तृतीयं कुरु शीष्णिमे निजं बिभेमिनाहं निरयात्पदच्युतो न पाशबन्धाद्व्यसनाद्दुरत्ययात् नैवार्थकृच्छ्राद्भवतो विनिग्रहाद् असाधुवादाद्भृशमुद्विजे यथा पुंसां श्लाघ्यतमं मन्ये दण्डमर्हत्तमार्पितं यं न माता पिता भ्राता सुहृदश्चादिशन्ति हि त्वं नूनमसुराणां नः परोक्ष परमो गुरुः यो नोऽनेकमदान्धानां विभ्रंशं चक्षुरादिशत् यस्मिन् वैरानुबन्धेन रूढेन विबुधेतराः बहवो लेभिरे सिद्धिं यामुहैकान्तयोगिनः तेनाहं निगृहीतोऽस्मि भवता भूरि कर्मणा बद्धश्च वारुणैः पाशैः नातिव्रीडेन च व्यते पितामहो मे भवदीयसम्मतः प्रह्राद आविष्कृतसाधुवादः भवद्विपक्षेण विचित्रवैशसं सम्प्राप्तितस्त्वत्परमस्वपित्रा किमात्मनानेन जहाति योऽन्तदः किं रिक्तहारे स्वजनाख्यदस्युभिः किं जायया संसृतिहेतुभूतया मर्त्यस्य गेहै किमिहायुषो व्ययः इत्थं स निश्चित्य पितामहो महान् अगाधबोधोऽभवतः पादपद्मं ध्रुवं प्रपेदे ह्यकुतो भयं जनाद् भीतस्वपक्षक्षपणस्य सत्तमग अताहमप्यात्मरिपोस्तवान्तिकं दैवेन नीतप्रसभं त्याजितश्रीः इदं कृतान्तान्तिकवर्तिजीवितम् यया ध्रुवं स्तब्धमतिर्न बुध्यते श्रीशुक उवाच तस्येत्थं भाषमाणस्य प्रह्रादो भगवत्प्रियः आजगाम कुरु श्रेष्ठ राकापतिरिवोत्थितः तमिन्द्रसेन स्वपितामहं श्रिया विराजमानं नलिनायते क्षणम् प्रांशुं पिशङ्गाम्बरमञ्जनत्विषं प्रलम्बबाहुं सुभगं समैक्षत तस्मै बलिर्वारुणपाशयन्त्रितः समर्हणं नोपजहारपूर्ववत् न नाम मूर्ध्नाश्रुविलोललोचनग सव्रीडनीचीन मुखो बभूवग स तत्र हासीनमुदीक्ष्य सत्पतिम् सुनन्दनन्दाद्यनुगैरुपासितम् उपेत्य भूमौ शिरसा महामना न नाम मूर्ध्ना पुलकाश्रुविक्लवग प्रह्राद उवाच त्वयैव दत्तं पदमैन्द्रमूर्जितं हृतं तदेवाद्य ततैव शोभनं मन्ये महानस्य कृतो ह्यनुग्रहो विभ्रंशितो यच्छ्रिय आत्ममोहनात् यया हि विद्वानपि मुह्यते यतः तत्को विचष्टे गतिमात्मनो यथा तस्मै नमस्ते जगदीश्वराय वै नारायणायाखिल लोकसाक्षिणे श्रीशुक उवाच तस्यानुशृण्वतो राजन् प्रह्रादस्य कृताञ्जलेः हिरण्यगर्भो भगवान् उवाच मधुसूदनम् बद्धं वीक्षपतिं साध्वी तत्पत्नी भयविह्वला प्राञ्जलिप्रणतोपेन्द्रं बभाषे वाङ्मुखी नृप विन्ध्यावलिरुवाच
क्रीडार्थमात्मन इदं त्रिजगत्कृतं ते स्वाम्यं तु तत्र कुधियो पर ईश कुर्युः कर्तु प्रभोस्तव किमस्यत आवहन्ति त्यक्तक्रियस्त्वदवरोपित कर्तृवादाः ब्रह्मोवाच भूतभावनभूतेश देवदेव जगन्मय मुञ्जैनं हृतसर्वस्वं नायमर्हति निग्रहं कृत्स्नातेनेन दत्ता भूः लोका कर्मार्जिताश्च ये निवेदितं च सर्वस्वं आत्मा विक्लवया धिया यत्पादयोरषटधी सलिलं प्रदाय दुर्वाङ्कुरैरपि विधाय सतीं सपर्याम् अप्युत्तमां गतिमसौ भजते त्रिलोकीं दाश्वानविक्लवमनाकतमार्तिमृच्छेत् श्रीभगवानुवाच ब्रह्मण्यमनुगृह्णामि तद्विशो विधुनोम्यहं यन्मदपुरुषस्तब्धो लोकं मां चावमन्यते यदा कदाचिज्जीवात्मा संसरन्निजकर्मभिः नानायोनिष्वनीशोऽयं पौरुषीं गतिमाव्रजेत् जन्मकर्मवयोरूप विद्यैश्वर्यधनादिभिः यद्यस्य न भवेत् स्तम्भः तत्रायं मदनुग्रहः मानस्तम्भनिमित्तानां जन्मादीनां समन्ततः सर्वश्रेयप्रदीपानां हन्त मुह्येन्न मत्परः एष दानवदैत्यानाम् अग्रणी कीर्तिवर्धनः अजयशीदजया मायां सीदन्नपि न मुह्यति क्षीणरिक्तश्च्युतस्थानात् क्षिप्तो बद्धश्च शत्रुभिः ज्ञातिभिश्च परित्यक्तो यातनामनुयापितः गुरुणा भर्त्सितः शप्तो जहौ सत्यं न सुव्रतः छलैरुक्तो मया धर्मो नायं त्यजति सत्यवाक् एष मे प्रापितस्थानं दुष्प्रापममरैरपि सावर्णैरन्तरस्यायं भवितेन्द्रो मदाश्रयः तावत् सुतलमध्यास्तां विश्वकर्म विनिर्मितं यन्नादयो व्याधयश्च क्लमस्तन्द्रापराभवः नोपसर्गानिवसतां सम्भवन्ति ममेक्षया इन्द्रसेन महाराज याहि भो भद्रमस्तु ते सुतलं स्वर्गिभिः प्रार्थ्यं ज्ञातिभिः परिवारितः न त्वामभिभविष्यन्ति लोकेशा किमुता परे त्वच्छासनातिगान् दैत्यान् चक्रं मे सूदयिष्यति रक्षिष्ये सर्वतोऽहं त्वां सानुगं सपरिच्छदं सदा सन्निहितं वीर तत्र मां द्रक्ष्यते भवान् तत्र दानवदैत्यानां सङ्गाते भाव आसुरः दृष्ट्वा मदनुभावं वै सद्यः कुण्ठो विनङ्क्ष्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामन प्रादुर्भावे बलिवामन संवादो नाम द्वाविंशोऽध्यायः।